नारायणीयं दशकं 6 श्लोकास् 6 to 10। मायाविलासहसितं मायाविलासहसितं श्वसितं समीरो श्वसितं समीरो जिह्वाजलं जिह्वाजलं वचनमीश वचनमीश शकुन्तपङ्क्तिः शकुन्तपङ्क्तिः सिद्धादयः सिद्धादयः स्वरगणा स्वरगणा मुकरन्ध्रमग्निः मुकरन्ध्रमग्निः देवाभुजाः स्तनयुगं स्तनयुगं तव धर्मदेवः तव धर्मदेवः मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्ठन्त्वधर्म इह देव मनःसुधांशुः मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवः वसनन्तु सन्ध्ये शेफप्रजापतिरसौ वृषणौ च मित्रः पृष्ठन्त्वधर्म इह देव मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवः वसनन्तु सन्ध्ये शेफप्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्दवमुखा गमनन्तु कालः विप्रादिवर्णभवनं वदनाब्जबाहुः चारूरुयुग्मचरणं करुणाम्बुधे श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहुश्चारूरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणः
अस्थिकुलानि शैलाः अस्थिकुलानि शैलाः नाड्यस्सरेत् नाड्यस्सरेत् समुदयः समुदयः तरवश्च रोम तरवश्च रोम जीयादितं जीयादितं वपुरनिर्वचनीयमीश वपुरनिर्वचनीयमीश संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाड्यस्सरित्समुदयस्तरवश्च रोम जीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगतात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।